नम्यस्साभूतानुगजप्तामृडयादिनः नमोऽस्तनीलग्रीवाय सहस्राक्षाय मेरुडे अथो ये अस्तलप्तानो हन्देभ्योऽकरन्नमः प्रपञ्चधन्मनस्तमयोरात्रियोज्याम् यास्तु देहस्त्रैरवत्पराता भगवो बव अवदत्यस्तनो सहस्राक्षते सुते निजेर्यहल्यानाम् मुखाधिवोनः सुमना भव यज्जन्तनक्कपत्रिकाविशल्यो वानवागम् मुदा अनेदन्नस्यैरव आपुरस्य निरङ्गतिः या देहे धर्मे घट्टमहत्ते बभूव देदनः तयास्तानेश्वरत्तमयक्तया परिभुजा नमस्ते अस्तायुधाजानाददाय विष्णवे वाद्यामृतते नमो बाहुभ्याङ्गवधन्मने परिते जन्मनो हेतिरस्तां गणक्य विश्वदः अथो यैर्विश्वतवारे अस्मन्निदेहिता नमस्ते भगवन्यश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाज्ञकालाय कालाज्ञरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे नान्ये दिशाञ्चपदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः प्रचोदामदये नमो नमः स्वस्मिञ्जराय त्रिदेवदेवतीनां पदये नमो नमो भव्यताय विद्यादिने नानां पदये नमो नमो हरिकेशाय वीदिने विष्टानां पदये नमो नमो भवस्य हेत्तेजगतां पदये नमो नमो रुद्राय ददाविने क्षेत्राणां पदये नमो नमः सूतायाहं यमनानां पदये नमो नमो रोहिताय त्वपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पदये नमो नमो उज्जयेन्द्रोजाय खण्डय देवस्त्रीणां पदये नमो नमः कृत्स्नवीताय धावते रत्नां पदये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पदये नमो नमः प्रभुवाय निषङ्गिने तेनानां पदये नमो नमो निषङ्गिने निर्दिवदेकश्चराणां पदये नमो नमो पञ्चदे परिपञ्चदे प्राजुनां पदये नमो नमो निजैनवे बलिजलायारण्यानां पदये नमो नमः श्रीकाव्यभ्यो जिगालोदभ्यो वह्नतां पदये नमो नमो शिवभ्यो रक्तञ्जनभ्यो प्रकृन्तानां पदये नमो नमो विष्णेहिने गिरिजनाय कलञ्जानां पदये नमो नमैषमभ्यो लम्बामिभ्यश्च वो नमो नम आलम्बाणेभ्यः प्रजुददानेभ्यश्च वो नमो नम आयच्छभ्यो विरुदभ्यश्च वो नमो नमोऽस्यभ्योरित्यभ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रभ्यश्च वो नमो नमः कृष्णभ्यो रामभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यश्च वो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यस्त्रगोहनेभ्यश्च वो नमो नमः वृक्षेभ्यो वत्सपतिभ्यश्च वो नमो नमः व्राजेभ्यो व्राजपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरोगेभ्यो विश्वरोगेभ्यश्च वो नमो नमः महभ्यः तुल्यकेभ्यश्च वो नमो नमः ऋषिभ्यो ऋषेभ्यश्च वो नमो नमः ऋषेभ्यो ऋषपतिभ्यश्च वो नमो नमः सेनाभ्यस्तेनानिभ्यश्च वो नमो नमः क्रद्रभ्यः सङ्ग्रहेद्रभ्यश्च वो नमो नमः स्तक्षभ्यो ऋतकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः मञ्जण्डेभ्यो ऋषादेभ्यश्च वो नमो नमः यदिभ्यो रत्नगभ्यश्च वो नमो नमः रगयभ्यः स्वनिभ्यश्च वो नमो नमः स्वाभ्यः सपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च वसुपतये च नमो नीलग्रीवाय च कण्ठाय च नमः प्रवर्तिने च कृतकेशाय च नमः सहस्राक्षाय च सरधन्मने च नमो गिरिजाय च विपिनाय च नमो मेढट्टवाय धेटवने च नमो सरस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो रुद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः आधुरेदाधिराय च नमः शीघ्रियाय च देव्याय च नमः वर्ण्याय च नमस्वन्याय च नमस्रादस्याय च देव्याय च
नमो ज्येष्ठाय जगन्निष्ठाय नमः पूर्वजाय जावरजाय नमो मध्यमाय जावगर्भाय नमो जगन्याय जगद्रियाय नमः स्वाध्याय जगन्याय नमो याम्याय दक्षेम्याय नमो पर्याय जगन्याय नमः स्वाध्याय जावरान्याय नमो कन्याय जगक्षाय नमः श्रवाय प्रदेश्रवाय नमः आसनेनाय शासनदाय नमः सूराय जाववेन्दते नमः वन्मने जवरोदिने नमः बिल्बिने जगभजने नमः सुराय सुरसेनाय च नमः दन्तव्याय हरण्याय नमः दृष्टवेद प्रभुताय नमः दुर्गाय जगन्नाय नमः निरङ्जने हेर्गिमते नमस्ते क्षेरवेदाय जने नमः स्वायुधाय सुदन्नने नमः श्रुत्याय जपत्याय नमः काट्याय जनेत्याय नमः सोत्याय सरस्याय नमो नाट्याय वेदन्ताय नमः कोट्याय नाट्याय नमः वत्याय वत्याय नमः मेघ्याय विद्युत्याय नमः प्रियाय नत्याय नमो वास्याय वेट्याय नमो वास्तव्याय वास्तवाय च नमः सोमाय रुद्राय नमस्ताम्राय चारुणाय नमः शङ्गाय वसुमतये नमो रुद्राय भीमाय नमो अग्रेयाय दूरे पदाय नमो हस्ते हनीगते नमो ऋक्केभ्यो हरिकेभ्यो नमस्काराय नमः शम्भवे नमः शम्भवे नमः शङ्कराय नमयस्कराय नमः शिवाय शिवधराय नमः देव्याय नमोल्याय नमः पार्याय भार्याय नमः प्रदरणाय तरणाय नमः आचार्याय लाभ्याय नमः नमः श्रीयत्याय प्रभात्याय नमयरण्याय प्रभत्याय नमः किगदिलाय दक्षयणाय नमः कवत्तिने नवरत्नये नमः भोज्याय गिरिक्याय नमः कल्याय रेक्याय नमः काट्याय गरुकेशाय नमः आनन्द्याय निवेद्याय नमः पागोलभ्याय जगज्जाय नमः सत्याय हरित्याय नमः लोक्याय लोलभ्याय नमः भोज्याय लोक्याय नमः पर्याय नमः नहत्याय नमः भगवानाय दारिद्र्ये नमः आकिलते नवरकिलते नमः वक्किलिकेभ्यो देवानागरुणकेभ्यो नमः विज्ञैनकेभ्यो नमः विचिन्नकेभ्यो नमः आनन्दकेभ्यो नमः आवीवकेभ्यः नामे अन्धरत्मने दरिद्रन्नैरलोहिता आपो वा अवक्षरमद आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा आयतनवान् भवति चन्द्रमद आयतनं वेद आयतनवान् भवति आपो वे चन्द्रमद आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनान् आयतनवान् भवति मातरं श्रियं पादय मे कुले